श्रीमहालक्ष्मी अष्टकं नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु रे नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तु रे सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु दे सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु दे आद्यन्तरहिदेवि आदिशक्तिमहेश्वरी योगजे योगशम्भुदे महालक्ष्मी नमोस्तु दे स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापाप हरे देवी महालक्ष्मी नमोस्तु दे पद्मासनस्तिदेवि दे परब्रह्मस्वरूपिणी परमेशि जगन्मारे महालक्ष्मी नमोस्तु दे श्वेदाम्बरधरे देवी मानालङ्कारभूषिदे जगत्स्थिरे जगन्मादे महालक्ष्मी नमोऽस्तु दे, दे, दे। महालक्ष्म्यष्टकस्तोत्रं महा य पडेद्भक्तिमा नर सर्वसिक्तिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं वडे नित्यं महापापविनाशनम् द्विगालं यप्पडे नित्यं धनधान्यं समन्विदा त्रिगालं यप्पडे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभा ॐ महादेवी